परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोग। अर्जुन उवाच एवं सततयुक्ताये भक्ताश्वं पर्युपासते ते चाव्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवान् उवाच मया वेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया पययोपेतास्ते मे युक्ततमा मतः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुटस्थम् अचलं ध्रुवम्। संनियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते पाप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकस्तरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हिर्गतिर्दुःखम् देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मम ध्यायन्तो उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसाम्। मयेवामानमाधत्वा मयि बुद्धिं निवेशय निवासिष्यसि मय्येव अथ उद्यं न संशय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो ममिच्छातुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतादप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथार्थवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ज्ञानकर्मफलत्यागं त्यागच्छन्ति अनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी। सन्तुष्टः सततं योगी यतात्मा गुणनिश्चयः मयार्पितमनोर्बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्मुदीयते लोको लोकान्मुदीयते जयः हर्षमस्य भयोद्वेगैः मुक्तः स च मे प्रियः। अनपेक्ष्य शुचिर्दक्ष उदासीनो अथव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। जो न हृष्यति न द्वेष्टि न शोचयति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् च स मे प्रियः। समाशत्रौ च मित्रे च तथा मानाप्यमानयोः तितृष्णा सुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दस्तुतिर्मुनिः सन्तुष्टो जनकीनति अनिकेतैस्थिरर्मति भक्तिमान् मे प्रियो नयः। एतु धर्मामृतमीदं रथोत्तं पर्युपासते श्रद्धतः मत्परमा भक्तास्तेति मे प्रियः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धनः तत्र श्रीविजयोर्भूतिः ध्रुवा नीतिर्मतिर्मतिः